चन्द्रगणेशयोः कथा। अद्य सङ्कटहरचतुर्थी। गणेशस्य काञ्चित् कथां पश्यामः। कदाचित् कुबेरः गणेशं भोजनार्थम् आहूतवान्। गणेशाय भोजनं बहु रोचते। सः अस्तु अहम् आगमिष्यामि इति उक्तवान्। तदा मूषिकस्य उपरि उपविश्य गणेशः गतवान्। लड्डुकं, पायसं, मोदकम्, अन्नं, क्वथितं, माषापूपान् इति बहु किमपि निर्मितवन्तः आसन्। गणेशः सर्वं खादितवान्। उदरं पूर्णं जातम्। तदा चलितुमेव न शक्तवान्। पुनः मूषिकस्य उपरि उपविश्य गणेशस्य गृहं प्रति निवृत्तवान्। आगमनवेलायां मार्गे कश्चन सर्पः आगतः। मूषिकस्य सर्पं दृष्ट्वा भीतिं प्राप्तवान्। तस्य कम्पनं च जातम्। ततः भीत्या पतितवान्। तेन सह गणेशः अपि पतितवान्। तं गणेशं दृष्ट्वा चन्द्रः हसितवान्। तदा गणेशस्य कोपः आगतः। मां दृष्ट्वा हसति, मम उपहासं करोति, तिष्ठतु, शापं ददामि इति उक्त्वा भवान् कृष्णः भवतु, भवन्तं कोऽपि न पश्यति इति शापं दत्तवान्। तदा चन्द्रस्य भीतिः, मास्तु मास्तु, कृपया शापं मा ददातु, कृपया मयि दयां करोतु इति प्रार्थनां कृतवान्। तदा गणेशः अस्तु, इतः परम् उपहासं मा करोतु, शापाय परिहारं वदामि इति उक्तवान्। प्रतिदिनं भवतः आकारः परिवर्तितः भवति। यावता पूर्णचन्द्रः न भवति तावता वर्धमानः भवति। यदा पूर्णचन्द्रः भवति ततः यावता सम्पूर्ण अन्धकारः न भवति तावता क्षीयमानः भवति इति। चन्द्रः वदति, अस्तु, धन्यवादः, इतः परं कस्यापि उपहासं न करोमि, कमपि दृष्ट्वा न हसामि, क्षम्यताम् इति क्षमायाचनमपि कृतवान्। गणेशः सर्पम् उदरे बद्ध्वा कैलासपर्वतं प्रति सुखेन गतवान्। कथा अवगता वा? प्रश्नाः। कः गणेशं भोजनार्थम् आहूतवान्? कः गणेशं भोजनार्थम् आहूतवान्? गणेशः कैलासपर्वतं प्रति आगमनवेलायां कः आगतः? गणेशः कैलासपर्वतं प्रति तस्य गृहं प्रति आगमनवेलायां कः आगतः? चन्द्रः किमर्थं हसितवान्? चन्द्रः किमर्थं हसितवान्? गणेशः चन्द्राय किं शापं दत्तवान्? गणेशः चन्द्राय किं शापं दत्तवान्? चन्द्रः किं क्षमायाचनं कृतवान्? चन्द्रः किं क्षमायाचनं कृतवान्?